శ్రీమతి నమ రోజుకో శ్లోకంలో భాగంగా సుందరకాండ నేర్చుకుందాం కాచిద్వీ పరిష్వ్య ప్రసూప్త సంప్రకాశతే ప్రకాశతేవీ పరిష్వజ్య ప్రసూప్త సంప్రకాశతే మహానదీ ప్రకీర్ణేవా महानदीप्रकीर्णेव नलिनी पोतमाश्रिता नलिनी पोतमाश्रितानैव अन्या कक्षगतेनैव मड्डुकेनासितेक्षणा मड्डूकेनासितेक्षणा अन्या कक्षगते नैव कक्षगतेनैव मड्डूकेनासितेक्षणा भामिनी भाति बालपुत्रेव वत्सला भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गी पटहम् चारु सर्वाङ्गी पीड्यसेते पीड्यसे पीड्यसे शुभस्तनी पीड्यसेते शुभस्तनी पटहं चारु सर्वाङ्गी पीड्यसेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी

प्रियतमं गृह्य सकामे वचकामिनी सकामे वचकामिनी रहःप्रियतमं गृह्य काचिद्वं वचकामिनी काचिद्वंसम्परिष्वज्यसुक्ता कमललोचना प्रियतमं गृह्या प्रियतमं गृह्य स कामेव च कामिनी विपञ्चीं परिगृह्यान्या विपञ्चीं परिगृह्यान्या नियता नृत्तशालिनी नियता नृत्तशालिनी विपञ्ची परिगृह्यान्या नियता नृतानि शालिनी निद्रावशमनुप्राप्ता निद्रावसमनुप्राप्ता सहकान्तेव भामिनी सहकान्तेव भामिनी निद्रावसमनुप्राप्ता सहकान्तेव भामिनी अन्या कनकसंकाशैः अन्या कनकसंकाशैः मृदुपीनैर्मनोरमैः मृदुपीनैर्मनोरमयैः मृदङ्गं परिपीड्यां गैः मृदङ्गं परिपीड्यां गैः प्रसुप्ता मत्तलोचना प्रसुप्ता पटलोचना भुज पार्श्वास्थेन भुज पार्श्वास्थेन कक्षगेण कृशोदरी पणवेन सहा सुप्ता मदकृतश्रमा पणवेन सहा सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या डिण्डिमं परिगृह्यान्या तथैव सक्तडिण्डिमा तथैव सक्तडिण्डिमा प्रसुप्ता तरुणं वत्सं प्रसुप्ता तरुणं वत्सम् उपगुह्येवभामिनी उपगुह्ये वामिनी काचिदाडम्बरं नारी भुजसंयोगपीडितम् काचिदाडम्बरं नारी भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता प्रसुप्ता मदमोहिता कलसीमपविध्यान्या प्रसुप्ता भाति भामिनी कलसीमपविद्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पसबला मालेव परिमार्जिता वसन्ते पुष्पसबला मालेव मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ पाणिभ्यां च कुचौ काचित् सुवर्णकलसोपमौ उपगुह्या बलासुप्ता उपगुह्या बलासुप्ता निद्राबलपराजिता निद्राबलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशा अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यशुश्रोणीं प्रसुप्ता मदविह्वला अन्यामालिङ्ग्यशुश्रोणीं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्यवरस्त्रियः आतोद्यानि विचित्राणि परिष्वज्यवरस्त्रियः निपीड्य च कुचैस् निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानि वा कामिन्यः कामुकानि वा तासामेकान्तस्ते विन्यस्ते, शयानां शयने शुभे सामेकान्तविन्यस्ते शयानां शयने शुभे ददर्शरूपसम्पन्नाम् अपरां सकपिस्त्रियं ददर्शरूपसम्पन्नाम् अपरां सकपिस्त्रियं मुक्तामणिसमायुक्ता ैः मुक्तामणिसमायुक्तैः भूषणैः सुविभूषिताम् भूषणैः सुविभूषिताम् विभूषयन्तीमिव सु विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम् विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम् विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम् गौरीं कनकवर्णाभाम् इष्टामन्तःपुरेश्वरीं गौरीं कनकवर्णाभा इष्टामन्तःपुरेश्वरीं कपिर्मोदरीं तत्र शयानां चारुरूपिणी कपिर्मोदरीं तत्र शयानां चारुरूपिणी स तां दृष्ट्वा महाबाहुः भूषितां मारुतात्मजः स तां दृष्ट्वा महाबाहुः भूषितां मारुतात्मजः तर्कयामासीतेति रूपयौवनसम्पदा तर्कयामासीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननं द हरियूथपः हर्षेण महता युक्तो ननं द हरियूथपः आस्फोटयामास चुचुम्बपुच्छम् आस्फोटयामासचुचुम्बपुच्छम् ननन्दचिक्रीड जगौ जगामा ननन्दचिक्रीड जगौ जगामा स्तम्भा नरो हन्निपपात भूमौ स्तम्भा नरो हन्निपपात भूमौ निदर्शयन् स्वाम् ప్రకృతి కపీనా నిదర్శయన్ స్వా పదవ సర్గ పూర్తి రేపు పదకొండవ సర్గ నేర్చుకుందాం